कैसे हो प्रिय भक्तों, यदि आपके जीवन में बहुत ज्यादा दुख, कष्ट और बाधाएं हैं और आप उन्हें हमेशा हमेशा के लिए दूर करना चाहते हैं तो माँ बगलामुखी का धन्यवाद करें, क्योंकि आज माँ बगलामुखी के आशीर्वाद से आपको यह वीडियो दिखा है। अब आपका बुरा समय समाप्त होने वाला है, क्योंकि स्वयं माता बगलामुखी आपको अब शरण प्रदान करना चाहती है। आप माता बगलामुखी की शक्ति से भली भांति परिचित होंगे। उनका स्वरूप दर्शन ही भक्तों का भय दूर कर देता है। इसलिए आज हम आपको भगवती पीताम्बरी माँ बगलामुखी का ऐसा घातक एवं महाशक्तिशाली शत्रु नाशक मंत्र सुनाने वाले हैं, जो केवल शत्रु का विनाश करने के लिए ही निर्मित किया गया है। इस मंत्र को केवल सुनकर छोड़ दें, आपका शत्रु पूरा दिन खटिया पर सड़ता रहेगा। जी हाँ भक्तों, यानी इधर आप इस मंत्र को सुनेंगे, उधर आपका शत्रु अपने पाप कर्म की सजा भुगतने लगेगा। अगर किसी दुश्मन ने आपका जीवन मुश्किल कर दिया है, आपको बेबस समझकर वह आपको सता रहा है, तो उस दुश्मन को भी आप इस मंत्र उच्चारण को सुनकर परास्त कर सकते हैं। भक्तों, इस मंत्र का प्रभाव कुछ इस प्रकार होगा कि सबसे पहले उसे माता बगलामुखी आपसे दोस्ती या सलाह करने की सद्बुद्धि प्रदान करेगी। वह आपसे दोस्ती करने के लिए खुद चलकर तुम्हारे पास आएगा या आपसे माफी मांगेगा। यदि वह ऐसा नहीं करता है तो आप समझ जाइए कि वह बहुत बड़ी सजा भुगतने वाले की कगार में खड़ा हो चुका है। इस मंत्र को सुनते ही उसकी सजा भुगतने की घड़ी चालू हो जाएगी, उस पर कोई रहम नहीं होगा। प्रिय भक्तों, बस आप इस शत्रु नाशक माँ बगलामुखी के मंत्र को 108 बार सुन के अपनी श्रद्धा बनाए रखें। इस मंत्र उच्चारण को सुनने से शत्रु बाधा नष्ट होने के साथ माता बगलामुखी की कृपा से धन वृद्धि के नए रास्ते बनते हैं। आपको व्यापार में या काम पर भी लाभ शुरू हो जाएगा, इसमें कोई शक नहीं है, क्योंकि मंत्र जाप और मंत्र उच्चारण सुनने में बहुत ही शक्ति होती है। आदिकाल से यह स्तुति चली आई हुई है। इस मंत्र उच्चारण को सुनते समय सच्ची श्रद्धा, पूर्ण विश्वास से भगवती पीताम्बरी माँ बगलामुखी को याद करते हुए संकट से मुक्ति एवं अपने परिवार की सुरक्षा और समृद्धि की कामना करें और माता से विनती करें। बस आप इस मंत्र ध्वनि को पूरा 108 बार सुने। भक्तों, यह बहुत ही शक्तिशाली मंत्र है। बीच में मंत्र को जानबूझकर छोड़कर ना जाएं। माता बगलामुखी के इस मंत्र जाप या श्रवण से कलेश, दुख, मन की सभी नकारात्मकता दूर हो जाती है। जब भी कोई मंत्र जाप करे या मंत्र उच्चारण करे तो उसे पूरा सुने, क्योंकि सनातन धर्म ग्रंथों की मान्यता के अनुसार 108 बार से कम किया गया मंत्र जाप फलदायी साबित नहीं हो पाता है। इसलिए मंत्र उच्चारण को पूरा सुने। तो चलिए अब मंत्र जाप आरंभ करते हैं। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ओम ह्रीं ऐं क्लीं श्री बगलानने मम रिपून नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि। देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र। मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा। ॐ ह्रीं ऐं क्लीं श्री बगलानने मम रिपून् नाशाय नाशाय ममे श्रवण्याणि देहि देहि शीघ्र मनोवांछितं साध्ये साध्ये ह्रीं स्वाहा।